समर्थ सद्गुरु साईनाथाय नमः ॐ दत्तात्रेयाय साईनाथाय नमः ॐ विश्वप्राणाय साईनाथाय नमः ॐ पञ्चभूतात्मस्वरूपाय नमः ॐ प्राणलिङ्गस्वरूपाय नमः ॐ विश्वलिङ्गाय नमः ॐ बहिरन्तर्व्यापिने नमः ॐ देहस्थ ृदिव्यापस्तेजो स्वरूपाय नमः ॐ चिद्रूपाय नमः ॐ चैतन्यलिङ्गाय नमः ॐ सर्वव्यापिने नमः विश्वसाक्षिणे नमः ॐ सर्वजीवस्वरूपाय नमः ॐ नामरूपरहिता य नमः ॐ निर्गुणाय नमः ॐ निश्चलाय नमः ॐ चञ्चलाय नमः ॐ अरिषड्वर्गविनाशकाय नमः य नमः ॐ दृगृपाय नमः ॐ हृदयाय नमः ॐ सर्वलोकात्मकाय नमः ॐ सर्वलोकसाक्षिणे नमः ॐ सर्वदेवता रूपिणे नमः ॐ आकाशगमनाय नमः राय नमः ॐ नानाथाय नमः ॐ योगाय नमः ॐ योगीश्वराय नमः ॐ योगयोग्याय नमः गम्याय नमः ॐ सर्वयोगिस्वरूपिणे नमः ॐ सिद्धिदाय नमः ॐ सिद्धाय नमः ॐ सिद्धियोगिने नमः राजाय नमः ॐ सकलसिद्धस्वरूपाय नमः ॐ सिद्धसङ्कल्पाय नमः ॐ सर्वसिद्धिसेविताय नमः ॐ सर्वसिद्धसेविताय नमः विघ्नराजाय नमः ॐ विघ्नहंत्रे नमः ॐ विचित्रवेषाय नमः ॐ चित्तचाञ्चल्यविनाशकाय नमः ॐ चित्तसाक्षिणे नमः भेदवर्जिताय नमः ॐ कृपाकटाक्षस्वरूपाय नमः ॐ कृपानिधये नमः ॐ करुणामूर्तये नमः ॐ समदर्शिने नमः नमः ॐ परमात्मस्वरूपाय नमः ॐ वर्षरूपकयज्ञकृते नमः ॐ सकालवर्षदात्रे नमः ॐ समसंरक्षकाय नमः ॐ सदाचारविग्रहाय नमः ॐ आचारवर्जिताय नमः ॐ आचार रोगनिवारिणे नमः ॐ सर्वशास्त्रस्वरूपिणे नमः चारसंसेविताय नमः ॐ वेदवेद्याय नमः ॐ वेदात्मने नमः ॐ वेदकर्त्रे नमः ॐ वेदसंरक्षकाय नमः य नमः ॐ यज्ञपुरुषाय नमः ॐ यज्ञभोक्त्रे नमः ॐ यजमानिने नमः ॐ ज्ञानयज्ञाय नमः ॐ बोधयज्ञाय नमः तये नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलाय नमः ॐ सङ्कल्पित सर्वलोकाय नमः ॐ आहाराय नमः ॐ निराहाराय नमः पादाय नमः ॐ तीर्थपालकाय नमः ॐ तीर्थकृते नमः ॐ त्रिकालज्ञाय नमः ॐ कालरहिताय नमः ॐ दृक् दृश्यभेदवर्जिताय नमः ॐ प्रणवाय नमः ॐ शब्दरूपिणे परब्रह्मणे नमः ॐ देवदेवाय नमः ॐ देवालयाय नमः सर्वधर्मसंसेविताय नमः ॐ सर्वधर्मसंस्थापकाय नमः ॐ धर्मस्वरूपाय नमः ॐ अवधूताय नमः ॐ लीलामानुषविग्रहाय नमः विलासाय नमः ॐ स्मृतिमात्रप्रसन्नाय नमः ॐ शिरिडीनिवासाय नमः ॐ निलयाय नमः ॐ भक्तभारभृताय नमः श्री सच्चिदानन्द सद्गुरु साईनाथ महाराज की जय जय जय